హాయ్ అండి, నేను మీ అమృత విజయ్. ఈరోజు శివరాత్రి సందర్భంగా నేను మా ఇంట్లో శివునికి అభిషేకం నిర్వహించానండి. మీరు కూడా లాస్ట్ వరకు వీడియో చూసేయండి, స్కిప్ చేయకోకుండా. ఎలా ఉందో కామెంట్లో చెప్పండి. నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. अथ पञ्चामृतस्नानमन्त्राः अथ क्षीरस्नानम् ॐ आप्याजस्व समेतुते विश्वतः सोमवृष्णिजम् भवामाजस्य सङ्गथे क्षीरस्नानं समर्पयामि शुद्धोदकेन स्नपयिष्ये ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः शुद्धोदकस्नानं समर्पयामि अथ दधिस्नानम् ॐ दधिक्राम्णो अकालिशं जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुं शितारिषत् दधिस्नानं समर्पयामि अथ शुद्धोदकस्नानम् वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुद्धोदकस्नानं समर्पयामि अथ आद्यस्नानम् ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वस्वभितोत्पुनात्मच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आद्यस्नानं समर्पयामि अथ शुद्धोदकस्नानम् ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः शुद्धोदकस्नानं समर्पयामि अथ मधुस्नानम् ॐ मधुवाता ऋतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुं रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधुस्नानं समर्पयामि अथ शुद्धोदकस्नानम् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् शुद्धोदकस्नानं समर्पयामि अथ शर्करास्नानम् ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादर्मित्राय वरुणाय भागवे बृहस्पतये मधुमाङ्गदाभ्यः शर्करास्नानं समर्पयामि अथ शुद्धोदकस्नानम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शुद्धोदकस्नानं समर्पयामि अथ फलस्नानम् ॐ याः फलिनीर्जा अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः अथ गन्धोदकस्नानम्
पुण्डरीकं सर्वभूतानां तामिहोपह्वये श्रियम् अथ पुष्पस्नानम् योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमासा अपां पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति अथ हिरण्योदकस्नानम् तत्सुवर्णगुं हिरण्यमभवत् तत्सुवर्णस्य हिरण्यस्य जन्म य एव गुं सुवर्णस्य हिरण्यस्य जन्म वेद सुवर्ण आत्मना भवति अथ भस्मोदकस्नानम् ॐ मानस्तोके तनये मानवाजुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते अथ दूर्वोदकस्नानम् काण्डात् प्ररोहन्ति परुषः परी एवानो दूर्वे प्रतनुसहस्रेण शतेन च अथ शुद्धोदकस्नानम् ॐ तच्छयोरावृणीमहे गातै यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 हरिः ओम् రోజు మా ఇంట్లో శివాభిషేకం పూజ పూర్తయిందండి. ఎలా ఉందో మీరు కూడా కామెంట్లో చెప్పండి. థ్యాంక్ యూ ఫర్ వాచింగ్ వీడియో. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ప్లీజ్ డూ సబ్స్క్రైబ్. మహాశివరాత్రి శుభాకాంక్షలు మీకు, మీ కుటుంబ